अन्नपूर्णादेवी अष्टोत्तरशतनामावली ॐ अन्नपूर्णायै नमः ॐ शिवायै नमः ॐ देव्यै नमः ॐ भीमायै नमः ॐ पुष्ट्यै नमः ॐ सरस्वत्यै नमः ॐ सर्वज्ञायै नमः ॐ पार्वत्यै नमः ॐ दुर्गायै नमः ॐ शर्वाण्यै नमः ॐ शिववल्लभायै नमः ॐ वेदवेद्यायै नमः ॐ महाविद्यायै नमः ॐ विद्यादात्रे नमः ॐ विशारदायै नमः ॐ कुमार्यै नमः ॐ त्रिपुरायै नमः ॐ बालाय नमः ॐ लक्ष्म्यै नमः ॐ नमः ॐ भयहारिण्यै नमः ॐ भवान्यै नमः ॐ विष्णुजनन्यै नमः ॐ ब्रह्मादिजनन्यै नमः ॐ गणेशजनन्यै नमः ॐ शक्त्यै नमः ॐ कुमारजनन्यै नमः ॐ शुभाय नमः ॐ भोगप्रदायै नमः ॐ भगवत्यै नमः ॐ भक्ताभीष्टप्रदायिन्यै नमः ॐ भवरोगहरायै नमः ॐ भव्यायै नमः ॐ शुभ्राय नमः ॐ परममङ्गलाय नमः ॐ भवान्यै नमः ॐ चञ्चलायै नमः ॐ गौर्यै नमः ॐ चारुचन्द्रखलादराय नमः ॐ विशालाक्ष्यै नमः ॐ विश्वमात्रे नमः ॐ विश्ववन्ध्याय नमः ॐ विलासिन्य नमः ॐ आर्यायै नमः ॐ कल्याणनिलयायै नमः ॐ रुद्रान्यै नमः ॐ कमलासनायै नमः ॐ शुभप्रदायै नमः ॐ शुभयै नमः ॐ अनन्तायै नमः ॐ वृत्तपीनपयोधरायै नमः ॐ अम्बायै नमः ॐ संहारमधन्यै नमः ॐ रुडान्यै नमः ॐ सर्वमङ्गलाय नमः ॐ विष्णुसंसेवितायै नमः ॐ सिद्धायै नमः ॐ ब्रह्मण्यै नमः ॐ सुरसेवितायै नमः ॐ परमानन्ददायै नमः ॐ शान्त्यै नमः ॐ परमानन्दरूपिण्यै नमः ॐ परमानन्दजनन्यै नमः ॐ परायै नमः ॐ आनन्दप्रदायिन्यै नमः ॐ परोपकारनिरतायै नमः ॐ परमायै नमः ॐ भक्तवत्सलायै नमः ॐ पूर्णचन्द्रभवदनायै नमः ॐ पूर्णचन्द्रनिभांशुकायै नमः ॐ शुभलक्षणसम्पन्नाय नमः ॐ शुभानन्दगुणार्णवायै नमः ॐ शुभसौभाग्यनिलयायै नमः ॐ शुभदायै नमः ॐ रतिप्रियायै नमः ॐ चण्डिकायै नमः ॐ चण्डमदन्यै नमः ॐ चण्डदर्पनिवारिण्यै नमः ॐ मार्ताण्डनयनाय नमः ॐ साध्वै नमः ॐ चन्द्राग्निनयनायै नमः सत्यै नमः ॐ पुण्डरीकहरायै नमः ॐ पूर्णाय नमः ॐ पुण्यदायै नमः ॐ पुण्यरूपिण्यै नमः ॐ मायातीतायै नमः ॐ श्रेष्ठमायायै नमः ॐ श्रेष्ठधर्मात्मवन्दिताय नमः ॐ असृष्ट्यै नमः ॐ सङ्गरहितायै नमः ॐ सृष्टिहेतवे नमः ॐ कपर्दिन्यै नमः ॐ रुषारूढाय नमः ॐ शूलहस्तायै नमः ॐ स्थितिसंहारकारिण्यै नमः ॐ मन्दस्मिताय नमः ॐ स्कन्धमात्रे नमः ॐ शुद्धचित्तायै <माहा>। नमः ॐ मुनिस्तुतायै नमः ॐ महाभगवत्यै नमः ॐ दक्षायै नमः ॐ दक्षाद्वरविनाशिन्यै नमः ॐ सर्वार्धदात्र्यै नमः ॐ सावित्र्यै नमः ॐ सदाशिवकुटुम्बिन्यै नमः ॐ नित्यसुन्दरसर्वाङ्ग्यै नमः ॐ सच्चिदानन्दलक्षणायै नमः ॐ इति श्री सम्पूर्णम्